प्रिय मित्रों नमस्कार। श्राद्ध पक्ष के दिनों में आज हम वराह पुराणांतर्गत मार्कंडेय ऋषि द्वारा लिखा हुआ पितृगीतम स्तोत्र का पाठ करेंगे, जिससे पितृ प्रसन्न होकर घर में सुख शांति का वरदान प्रदान करते हैं। आइए पाठ शुरू करते हैं। पितृगीतम मार्कंडेय उवाच अपि धन्यः कुले जायादस्माकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वतो याधिकं वसु विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यति अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञास्तनमात्र विभवो नरः असमर्थोन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति दुजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्य सामर्थ्ययुतः करैर्गृह्यासितांस्तिलान् प्रणम्य दुजमुख्याय कस्मैचिदपि दास्यति तिलैः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यति यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्माद् भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरौ मयैतौ भुजौ ततौ वर्तमनिमारुतस्य इत्येवं पितुर्भिगीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते दुजः। मार्कण्डेय उवाच अपि धन्यः कुले जायादस्माकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वतो याधिकं वसु विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यति अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञास्तनमात्र विभवो नरः असमर्थोन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति दुजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्य सामर्थ्ययुतः करैर्गृह्यासितांस्तिलान् प्रणम्य दुजमुख्याय कस्मैचिदपि दास्यति तिलैः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यति यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्माद् भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरौ मयैतौ भुजौ ततौ वर्तमनिमारुतस्य इत्येवं पितुर्भिगीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते दुजः। मार्कण्डेय उवाच अपि धन्यः कुले जायादस्माकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वतो याधिकं वसु विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यति अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधीः
भोजयिष्यति विप्राज्ञास्तनमात्रविभवो नरः असमर्थोन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति दुजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्यसामर्थ्ययुतः करैर्गृह्यासितांस्तिलान् प्रणम्य दुजमुख्याय कस्मैचिदपि दास्यति तिलैः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यति यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्माद्भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरौ मयैतौ भुजौ ततौ वर्तमनिमारुतस्य इत्येवं पितुर्भिगीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते दुजः। मार्कण्डेय उवाच अपि धन्यः कुले जायादस्माकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वतो यादिकं वसु विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यति अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञास्तनमात्रविभवो नरः असमर्थोन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति दुजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्यसामर्थ्ययुतः करैर्गृह्यासितांस्तिलान् प्रणम्य दुजमुख्याय कस्मैचिदपि दास्यति तिलैः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यति यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्माद्भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरौ मयैतौ भुजौ ततौ वर्तमनिमारुतस्य इत्येवं पितुर्भिगीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते दुजः। मार्कण्डेय उवाच अपि धन्यः कुले जायादस्माकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वतो यादिकं वसु विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यति अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञास्तनमात्रविभवो नरः असमर्थोन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति दुजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्यसामर्थ्ययुतः करैर्गृह्यासितांस्तिलान् प्रणम्य दुजमुख्याय कस्मैचिदपि दास्यति तिलैः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यति यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्माद्भक्त्या युक्तः प्रदास्यति
सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरौ मयैतौ भुजौ ततौ वर्तमनिमारुतस्य इत्येवं पितुर्भिगीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः। मार्कण्डेय उवाच अपि धन्यः कुले जायादस्माकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वतो यादिकं वसु विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यति अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञास्तनमात्रविभवो नरः असमर्थोन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति दुजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्य सामर्थ्ययुतः करैर्गृह्यासितांस्तिलान् प्रणम्य दुजमुख्याय कस्मैचिदपि दास्यति तिलैः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यति यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्माद् भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरौ मयैतौ भुजौ ततौ वर्तमनिमारुतस्य इत्येवं पितुर्भिगीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः। मार्कण्डेय उवाच अपि धन्यः कुले जायादस्माकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वतो यादिकं वसु विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यति अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञास्तनमात्रविभवो नरः असमर्थोन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति दुजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्य सामर्थ्ययुतः करैर्गृह्यासितांस्तिलान् प्रणम्य दुजमुख्याय कस्मैचिदपि दास्यति तिलैः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यति यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्माद् भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरौ मयैतौ भुजौ ततौ वर्तमनिमारुतस्य इत्येवं पितुर्भिगीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः। मार्कण्डेय उवाच अपि धन्यः कुले जायादस्माकं मतिमान् नरः
अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वतो याधिकं वसु विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यति अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञास्तनमात्रविभवो नरः असमर्थोन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति दुजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्यसामर्थ्ययुतः करैर्गृह्यासितांस्तिलान् प्रणम्य दुजमुख्याय कस्मैचिदपि दास्यति तिलैः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यति यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्माद्भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरौ मयैतौ भुजौ ततौ वर्तमनिमारुतस्य इत्येवं पितुर्भिगीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते दुजः। मार्कण्डेय उवाच अपि धन्यः कुले जायादस्माकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वतो याधिकं वसु विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यति अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञास्तनमात्रविभवो नरः असमर्थोन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति दुजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्यसामर्थ्ययुतः करैर्गृह्यासितांस्तिलान् प्रणम्य दुजमुख्याय कस्मैचिदपि दास्यति तिलैः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यति यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत्तस्माद्भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरौ मयैतौ भुजौ ततौ वर्तमनिमारुतस्य इत्येवं पितुर्भिगीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते दुजः। मार्कण्डेय उवाच अपि धन्यः कुले जायादस्माकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वतो याधिकं वसु विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यति अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञास्तनमात्रविभवो नरः असमर्थोन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति दुजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्राप्यसामर्थ्ययुतः करैर्गृह्यासितांस्तिलान् प्रणम्य दुजमुख्याय कस्मैचिदपि दास्यति
तिलैः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यति। यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत् तस्माद् भक्त्या युक्तः प्रदास्यति। सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्चैः पठिष्यति। न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितृन्नतोऽस्मि। तृप्यन्तु भक्त्या पितरौ मयैतौ भुजौ ततौ वर्तमनि मारुतस्य। इत्येवं पितुर्भिगीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः। मार्कण्डेय उवाच अपि धन्यः कुले जायादस्माकं मतिमान् नरः अकुर्वन् वित्तसाढ्यं यः पिण्डान्नो निर्वपिष्यति। रत्नवस्त्रमहायानं सर्वतो यादिकं वसु विभवे सति विप्रेभ्यः अस्मान्नुद्दिश्य दास्यति। अन्येन वान्यथा शक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञास्तनमात्रविभवो नरः। असमर्थोन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति दुजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां। तत्राप्य सामर्थ्ययुतः करैर्गृह्यासितांस्तिलान् प्रणम्य दुजमुख्याय कस्मैचिदपि दास्यति। तिलैः सप्ताष्टभिर्वापि समवेतं जलाञ्जलिं भक्तिनम्रः समुद्दिश्य योऽस्माकं सम्प्रदास्यति। यतः कुतश्चित् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रीणयेत् तस्माद् भक्त्या युक्तः प्रदास्यति। सर्वाभावे वनं गत्वा कक्षमूलप्रदर्शकः सूर्यादिलोकपालानामिदमुच्चैः पठिष्यति। न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितृन्नतोऽस्मि। तृप्यन्तु भक्त्या पितरौ मयैतौ भुजौ ततौ वर्तमनि मारुतस्य। इत्येवं पितुर्भिगीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः। वराहपुराणे आदिकृतवृत्तन्ते श्राद्धकल्पो नाम त्रयोदशोऽध्यायः। पितृगीतं संपूर्णम्। पितृपक्ष के इन दिनों में 11 पाठ श्रवण करने से पितृदेवता प्रसन्न होकर सुख शांति का आशीर्वाद देते हैं। आप पाठ अवश्य श्रवण करें और हमारे चैनल को भी ज़्यादा से ज़्यादा सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। मिलते हैं एक और वीडियो में।